यज्ञान् यज्ञान् व्यादिशत् व्यादिशत्सः व्यादिशदिति आदिशत् स आत्मन् आत्मन्नाज्यम् आज्यमधत्त अधत्ततम् तम् देवाः देवा अब्रुवन् अब्रुवन्नेषः एष वावयज्ञः यज्ञो यत् यदाज्यम् आज्यमपि अप्येव एव नः नोऽत्र अत्रास्तु अस्त्विति इति सः सोऽब्रवीत् अब्रवीद्यजानुवः व आज्यभागौ आज्यभागावुप आज्यभागावित्याज्या भागौ उपस्तृणान् अभिघारयान् घारयानिति इति तस्माद्यजन्ति यजन्त्याज्यभागौ आज्यभागावुप आज्यभागावित्याज्या भागौ उपस्तृणन्ति अभिघारयन्ति घारयन्ति ब्रह्मवादिनः ब्रह्मवादिनो वदन्ति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति कस्मात् सत्यात् यातयामान्यन्यानि यातयामानीति यातयामानि अन्यानि हवेगुंषि हवेगस्य यातयामम् अयातयाममाज्यम् अयातयाममित्ययातयामम् आज्यमिति इति प्राजापत्यमिति प्राजापत्यम् इति ब्रूयादयातयामा अयातयामाहि अयातयामेत्ययातयामा हि देवानाम् प्रजापतिरिति प्रजापतिः इति छन्दागुंसि अक्रामन्न नवः वो भागानि अभागानि हव्यम् वक्ष्याम इति तेभ्यः चतुरवत्तमधारयन् चतुरवत्तमिति चतुः अवत्तम् अधारयन् पुरोनुवाक्यायै याज्यायै पुरोनुवाक्याया इति पुरः अनुवाक्यायै याज्यायै देवतायै वषट्काराय यत् वषट्कारायेति वषट्काराय यच्चतुरवत्तम् जुहोति चतुरवत्तमिति चतुः अवत्तम् जुहोति छन्दागुस्येव तत्प्रीणाति तान्यस्य अस्य प्रीतानि देवेभ्यो हव्यम्
हव्यम् वहन्ति वहन्त्यङ्गिरसः अङ्गिरसो वै वा इतः इत उत्तमाः उत्तमाः सुवर्गम् उत्तमा इत्युतोत्तमाः सुवर्गम् लोकम् सुवर्गमिति सुवहाकम् लोकमायन् आयन् तदृषयः ऋषयो यज्ञभास्तु यज्ञभास्त्वभ्यवायन् यज्ञभास्त्विति यज्ञभास्तु अभ्यवायन्ते अभ्यवायन्नित्यभि अवायन् ते पश्यन् अवश्यन् पुरोडाशम् पुरोडाशम् कूर्मम् कूर्मम् भूतम् भूतकं सर्पन्तम् सर्पन्तम् तमब्रुवन् अब्रुवन्निन्द्राय इन्द्राय ध्रियस्व ध्रियस्व बृहस्पतये बृहस्पतये ध्रियस्व ध्रियस्व विश्वेभ्यः विश्वेभ्यो देवेभ्यः देवेभ्यो ध्रियस्व ध्रियस्वेति इति सः स नाध्रियत अध्रियत तमब्रुवन् अब्रुवन्नग्नये अग्नये ध्रियस्व ध्रियस्वेति इति सः सोऽग्नये अग्नये ध्रियत अध्रियत यदाग्नेयः आग्नेयोऽष्टाकपालः अष्टाकपालो माभास्यायाम् अष्टाकपाल इत्यष्टाकपालः अमावास्यायाम् च अमावास्यायामित्यमावास्यायाम् च पौर्णमास्याम् पौर्णमास्याम् च पौर्णमास्यामिति पौर्णमास्याम् चाच्युतः अच्युतो भवति भवति सुवर्गस्य सुवर्गस्य लोकस्य सुवर्गस्येति सुवहागस्य लोकस्याभिजित्यै अभिजित्यैतम् अभिजित्यादित्यभिजित्यै तमब्रुवन् अब्रुवन् कथा कथास्थाः अहास्था इत्यनुपाक्तः अनुपाक्तो भूमम् अनुपाक्त इत्यनुपाक्तः अभूवमिति इत्यब्रवीत् अब्रवीद्यथा यथाक्षः अक्षोऽनुपाक्तः अनुपाक्तो वाक्षति अनुपाक्त इत्यनुपाक्तः अवाक्षत्येवम् अवाक्षतीत्यवाक्षति एवमवारम् आरमिति इत्युपरिष्टात् उपरिष्टादभ्यज्य अभ्यज्याधस्तात् अभ्यज्येत्यभिअज्य अधस्तादुपानक्ति अनक्ति सुवर्गस्य सुवर्गस्य लोकस्य सुवर्गस्येति सुवहागस्य लोकस्य समष्ट्यै समष्ट्यै सर्वाणि समष्ट्यादिति समष्ट्यै सर्वाणि कपालानि कपालान्यभिप्रथयति प्रथयति तावतः पुरोडाशानमुष्मिन् अमुष्मिन्लोके अभिजयति जयति यः यो विदग्धः सः विदग्ध इति विदग्धः स नैरृतः नैरृतो यः
नैरृत इति नैः ऋतः यो श्रुतः अश्रुतः सः स रौद्रः रौद्रो यः यः श्रुतः श्रुतः सः स देवः स देवस्तस्मात् स देव इति स देवः तस्मादविदहता अविदहता श्रुतं कृत्यः अविदहतेत्यविदहता श्रुतं कृत्यः स देवत्वाय श्रुतं कृत्य इति श्रुतं कृत्यः स देवत्वाय भस्मना स देवत्वायेति स देवत्वाय भस्मनाभि अभिवासयति वासयति तस्मात् मागुंसेनास्थि अस्थि छन्नं वेदेन वेदेनाभि अभिवासयति वासयति तस्मात् केशैः शिरश्छन्नं प्रच्युतं वै प्रच्युतमिति प्राच्युतम् एतदस्मात् लोकादगतम् अगतम् देवलोकं यत् देवलोकमिति देवलोकम् यच्छ्रुतम् श्रुतगो हविः हविरनभिघारितम् अनभिघारितमभिघार्य अनभिघारितमित्यनभिघारितम् अभिघार्येत्यभिघार्य उद्वासयति वासयति देवत्रैव देवत्रेति देवत्रा एवैनत् एनद्गमयति गमयति यदि यद्येकम् कपालम् नश्येदेकः एको मासः संवत्सरस्यानवेतः संवत्सरस्येति संवत्सरस्य अनवेतस्यात् अनवेत इत्यनवइतः स्यादथ अथ यजमानः प्रमीयेत यद्वे नश्येताम् द्वे नश्येताम् द्वौ वासौ संवत्सरस्यानवेतौ संवत्सरस्येति संवत्सरस्य अनवेतौ स्याताम् अनवेतावित्यनवइतौ स्यातामथ अथ यजमानः प्रमीयेत संख्यायेति संख्याय उद्वासयति वासयति यजमानस्य गोपीठाय यदि नश्येदाश्विनम् द्विकपालम् द्विकपालमिति द्विकपालम् निर्वपेद्यावा पृथिव्यमेककपालम् द्यावा पृथिव्यमिति द्यावा पृथिव्यम् एककपालमश्विनौ एककपालमित्येककपालम् अश्विनौ वै
यजौताभ्याम् ताभ्यामेव अस्मै भेषजम् करोति द्या वा पृथिव्य एककपालः या वा पृथिव्य इति द्या वा पृथिव्यः एककपालो भवति एककपाल इत्येककपालः भवत्यनयोः अनयोर्वै वा एतन्नश्यति यत् यम् नश्यति नश्यत्यनयोः अनयोरेव एनद्विन्दति प्रतिष्ठित्यानि प्रतिष्ठित्यै देवस्य त्वा सवितुः प्रसवे प्रसव इति प्रसवे इति स्फ्यमा आदत्ते दत्ते प्रसूत्या अश्विनोः प्रसूत्या इति प्रसूत्यै अश्विनोर्बाहुभ्यामिति बाहुभ्याम् इत्याह आहाश्विनौ हि देवानामध्वर्यो आस्ताम् अध्वर्यो इत्यध्वर्यो आस्ताम् पोष्णो हस्ताभ्यामिति इत्याह यत्यै शतभृष्टिरिति शतभृष्टिः असि वानस्पत्यो द्विशतः द्विशतो वध इति इत्याह आह वज्रमेव सगृह्यति भ्रातृव्याय प्रहरिष्यन् प्रहरिष्यन्निति प्रहरिष्यन् स्तम्भयजुर्हरति स्तम्भयजुरिति स्तम्भयजुः हरत्येतावती वै पृथिवी यावती वेदिस्तस्या एतावत एव भ्रातृव्यन्निः निर्भजति तस्मान्नाभागम् अभागन्निः निर्भजति भजति हरति त्रय इमे लोकाः एभ्यः एवैनम् लोकेभ्योनिः भजति तूष्णीम् चतुर्थगो हरत्यपरिमितात् अपरिमितादेव अपरिमितादित्यपरिमितात् एनन्निः निर्भजति भजत्युत उद्धन्ति हन्ति देवास्याः अमेध्यम् तदप अपहन्ति हन्त्युत उद्धन्ति हन्ति तस्मादोषधयः परा
छिनन्ति मूलम् मूलम् छिनन्ति छिनन्ति भ्रातृव्यस्यैव एव मूलम् मूलम् छिनत्ति पितृदेवत्यादिघाता पितृदेवत्येति पितृदेवत्या अधिघातेयति अधिघातेत्यधिघाता यदीं खनति प्रजापतिना यज्ञमुखेन प्रजापतिनेति प्रजापतिना यज्ञमुखेन संहिताम् यज्ञमुखेनेति यज्ञमुखेन संहितामिति संहिताम् प्रतिष्ठायै खनति प्रतिष्ठायादिति प्रतिष्ठायै खनति यजमानमेव प्रतिष्ठां गमयति प्रतिष्ठामिति प्रतिष्ठां गमयति दक्षिणतो वर्षीयसीं करोति देवयजनस्यैव देवयजनस्येति देवयजनस्य एव रूपमकः पुरीशवतीं करोति पुरीशवतीमिति पुरीशवतीं करोति प्रजा वै प्रजेति प्राजा वै पशवः पुरीशम् प्रजयेति प्राजया एवैनम् पशुभिः पुरीशवन्तम् पशुभिरिति पशुभिः पुरीशवन्तम् करोति पुरीशवन्तमिति पुरीशवन्तम् करोत्युत्तरम् परिग्राहम् उत्तरमित्युत्तरम् परिग्राहमिति परिग्राहम् गृह्णात्येतावती वै पृथिवी यावती वेदिस्तस्या एतावत एव भ्रातुर्यम् निर्भज्येति निर्भज्य आत्मन उत्तरम् परिग्राहम् उत्तरमित्युत्तरम् परिग्राहम् परिग्राहमिति परिग्राहम् गृह्णाति क्रूरमिव वै वा एतत् करोति यद्वेदिम् करोति धासि असि स्वधा असि स्वधेति स्वाधा असीति इति यो युप्यते शान्त्यै प्रोक्षणीरिति प्रोक्षणीः आसादयति सादयत्यापः आपो वै रक्षोघ्नीरिति रक्षः घ्नीः रक्षसामपहत्यै स्भ्यस्य अपहत्या इत्यपहत्यै स्भ्यस्य वर्त्मन् सादयति यज्ञस्य सन्तत्यै
सन्दत्यादिति सन्दत्यै यम् द्विष्यात् तम् ध्यायेत् शुचा शुचैव एवैनम् येनमर्पयति अर्पयतीत्यर्पयति ब्रह्मवादिनो वदन्ति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्त्यद्भिः अद्भिर्हवीगुंषि अद्भिरित्यदुर्भिः हवीगुंषि प्रोक्षीः औक्षीः केनापः अप इति ब्रह्मणेति इति ब्रूयादद्भिः अद्भिरित्यदुर्भिः एव हवीगुंषि प्रोक्षति ब्रह्मणा प्रोक्षतीति प्रोक्षति ब्रह्मणापः अप इद्मा बर्हिः इद्मा बर्हिरितीद्मा बर्हिः प्रोक्षति मेध्यमेव एवैनत् करोति वेदिम् प्रोक्षति रुक्षत्युर्क्षा अर्क्षा वै वा एषा अलोमका मेध्या अनेध्यायत् यद्वेदिः मेध्यामेव एनाम् करोति दिवे त्वान्तरिक्षाय त्वा पृथिव्यै त्वा त्वेति इति बर्हिरासाद्य प्रोक्षति उक्षत्येभ्यः एभ्य एवैनत् एनल्लोकेभ्यः प्रोक्षति उक्षति क्रूरमिव वै वा एतत् करोति खनत्यपः अपो नयति शान्त्यै पुरस्तात् प्रस्तरम् गृह्णाति प्रस्तरमिति प्रस्तरम् गृह्णाति मुख्यमेव एवैनम् करोति इयन्तम् गृह्णाति प्रजापतिना यज्ञमुखेन प्रजापतिनेति प्रजापतिना यज्ञमुखेन संवितम् यज्ञमुखेनेति यज्ञमुखेन संवितम् बर्हिः संवितमिति संवितम् बर्हिः स्तृणाति प्रजा वै प्रजा इति प्रजाः वै बर्हिः पृथिवी वेदिः प्रजाः प्रजा एव प्रजा इति प्रजाः एव पृथिव्याम् प्रति स्थापयत्यनतिदृष्टम् गृस्तृणाति अनतिदृष्टमित्यनतिदृष्टम् स्तृणाति प्रजयेति प्रजया एवैनम् पशुभिरनतिदृष्टम् पशुभिरिति पशुभिः अनतिदृष्टम्
करोति दृष्टमित्यनति दृष्टम् करोत्युत्तरम् उत्तरम् बर्हिषः उत्तरमित्युत्तरम् बर्हिषः प्रस्तरम् प्रस्तरगम् साधयति प्रस्तरमिति प्रास्तरम् साधयति प्रजाः प्रजा वै प्रजा इति प्रजाः वै बर्हिः बर्हिर्यजमानः यजमानः प्रस्तरः प्रस्तरो यजमानम् प्रस्तर इति प्रस्तरः यजमानमेव एव यजमानात् अयजमानादुत्तरम् उत्तरम् करोति उत्तरमित्युत्तरम् करोति तस्मात् तस्मात् यजमानः यजमानो यजमानात् अयजमानादुत्तरः उत्तरोऽन्तः उत्तर इत्युत्तरः अन्तर्दधाति दधाति व्यावृत्यै व्यावृत्या अनक्ति व्यावृत्या इति आवृत्ति अनक्ति हविष्कृतम् हविष्कृतमेव हविष्कृतमिति हविः कृतम् एवैनम् एनकम् सुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुवर्गम् लोकम् गमयति गमयति त्रेधा त्रेधा नक्ति अनक्ति त्रयः त्रय इमे इमे लोकाः लोका येभ्यः येभ्य एवैनम् एनम् लोकेभ्यः लोकेभ्यो नक्ति अनक्तिना न प्रति प्रतिशृणाति शृणाति यत् यत्प्रतिशृणीयात् प्रतिशृणीयादनोऽर्थम् भावुकम् प्रतिशृणीयादिति प्रतिशृणीयात् अनोऽर्थम् भावुकम् यजमानस्य अनोऽर्थम् भावुकमित्यनोऽर्थम् भावुकम् यजमानस्य स्यात् स्यादुपरि उपरि वा इव प्रहरति हरत्युपरि उपरि वा इव हि सुवर्गः सुवर्गो लोकः सुवर्ग इति सुवर्गः लोको नियच्छति यच्छति वृष्टिम् वृष्टिमेव एवास्मै अस्मै प्रयच्छति यच्छति नात्यग्रम् अत्यग्रम् अत्यग्रमित्यति अग्रम् प्रहरेत् हरेद्यत् यदत्यग्रम् अत्यग्रम् प्रहरेत् अत्यग्रमित्यति अग्रम् प्रहरेदत्यासारिणी प्रहरेदिति प्रहरेत् अत्यासारिण्यध्वर्योः अत्यासारिणीत्यति आसारिणी अध्वर्योर्नाशुका नाशुका स्यात् स्यान्ना न पुरस्तात् पुरस्तात् प्रति प्रत्यस्येत् अस्येद्यत् यत्पुरस्तात् पुरस्तात् प्रत्यस्येत् प्रत्यस्येत् सुवर्गात् प्रत्यस्येदिति प्रति अस्येत् सुवर्गाल्लोकात् सुवर्गादिति सुवर्गात् लोकात् यजमानम् यजमानम् प्रति प्रतिनुदेत् नुदेत् प्राञ्चम् प्राञ्चम् प्रहरति हरति यजमानम् यजमानमेव एव सुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुवर्गम् लोकम् गमयति गमयति न विश्वञ्चम् विश्वञ्चम् वियुयात्
युयाद्यत् यद्विश्वञ्जम् विश्वञ्जम् वियुयात् वियुयात्स्त्रे युयादिति वियुयात् स्त्रियस्य अस्य जायेत जायेतोर्ध्वम् ऊर्ध्वमुत उद्यौरि यौर्ध्वम् ऊर्ध्वमिव इव हि पुगुंसः पुगुंसः पुमानेव एवास्य अस्य जायते जायते यत् यत्स्येन स्येन वा उपवेशेन उपवेशेन वा उपवेशेनेत्युपवेशेन भायो युप्येत यो युप्येत स्तुतिः स्तुतिरेव एवास्य अस्य सा हस्तेन हस्तेन यो युप्यते यजमानस्य गोपीठाय गोपीठाय ब्रह्मवादिनः वदन्ति ब्रह्मवादिनः इति ब्रह्मवादिनः वदन्ति किं यज्ञस्य यजमानः यजमान इति प्रस्तरः प्रस्तर इति प्रास्तरः इति तस्य क्व सुवर्गः सुवर्गो लोकः सुवर्ग इति सुवर्गः लोक इति इत्याहवनीयः आहवनीय इति आहवनीय इत्याहवनीयः इति ब्रूयात् ब्रूयाद्यत् यत्प्रस्तरम् प्रस्तरमाहवनीये प्रस्तरमिति प्रस्तरम् आहवनीये प्रहरति आहवनीय इत्याहवनीये प्रहरति यजमानम् प्रहरतीति प्रहरति यजमानमेव एव सुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुवर्गम् लोकम् गमयति गमयति वै वा एतद्यजमानः यजमानो लिशते यत्प्रस्तरम् प्रस्तरम् यो युप्यन्ते प्रस्तरमिति प्रस्तरम् यो युप्यन्ते बर्हिरनो प्रहरति हरति शान्त अनारम्भणः अनारम्भण इव अनारम्भण इत्यनारम्भणः इव वै वा एतर्ह्यध्वर्युः अध्वर्युः सः स ईश्वरः ईश्वरो वेपनः वेपनो भवितोर्ध्रुवा ध्रुवासि असीति इवामभिमृशति इयम् वै ध्रुवा ध्रुवास्याम् अस्यामेव एव प्रतिष्ठति न वेपनः वेपनो भवति भवत्यगा आहयत ब्रूयादगन्न अगन्नग्निः अग्निरिति इत्यग्नौ अग्नावग्निम् अग्निम् गमयेन्निः निर्यजमानम् यजमानगम् सुवर्गात् सुवर्गाल्लोकात् सुवर्गादिति सुवर्गात्
यजमानम् यजमानमेव एव सुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकम् गमयति गमयतीति गमयति अग्नेस्त्रयः त्रयो ज्यायागुंसः ज्यायागुंसो भ्रातरः भ्रातर आसन् आसन् ते देवेभ्यः देवेभ्यो हव्यम् हव्यम् वहन्तः वहन्तः प्रामीयन्त अमीयन्त सः सोऽग्निः अग्निरभिभेद अभिभेदित्थम् इत्थम् वावस्यः स्य आर्तिम् आर्तिमा आरिष्यति अरिष्यतीति इति सः स विलायत विलायत सः सोमः अपः प्राविशत् अविशत्तम् तम् देवाः देवताः प्रैषमैच्छन् प्रैषमिति प्रादेशम् ऐच्छन्तम् तम् मत्स्यः प्राब्रवीद अब्रवीत्तम् तमशपत् अशपद्धिया धिया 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 त्वा धिया धियेति धिया धिया त्वावध्यासुः वध्यासुर्यः यो मा प्रावोचः अवोच इति तस्मान्मत्स्यम् धिया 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 घ्नन्ति धिया धियेति धिया धिया घ्नन्ति सप्तः सप्तो हितम् तमनो अन्नविन्दन् अविन्दन्तम् तमब्रुवन्नुप उपनः न आवर्तस्व वर्तस्व हव्यम् हव्यन्नः नो वहेति इति सः सोऽब्रवीत् अब्रवीत्वरम् परम् वृणय्युः यदेव एव गृहीतस्याहुतस्य बहिः परिधि स्कन्दात् बहिः परिधीति बहिः परिधि स्कन्दात् तन्मे भ्रातॄणाम् भागधेयमसत् भागधेयमिति भागधेयम् असदिति इति तस्माद्यत् यद्गृहीतस्याहुतस्य बहिः परिधि स्कन्दति बहिः परिधीति बहिः परिधि स्कन्दति तेषाम् तद्भागधेयम् तान् भागधेयमिति भागधेयम् तानेव तेन प्रीणाति परिधीन् परिधीनिति परिदधाति रक्षसामपहत्यै स्पर्शयति रक्षसा श्रियकान्ताय कल्याण निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्
नमो वेङ्कटेशाय ॐ